नमः संस्कृताय मित्रों, आज हम देखेंगे शिवराज विजय का ऐतिहासिक उपन्यास। शिवराज विजय अंबिका दत्त व्यास की कृति है। प्रथमो विरामः। विष्णुः माया भगवती यया सम्मोहितं जगत् हिंसा सा पापेन विहिंसितः खलः साधु समत्वेन भयाद् विमुच्यते। अरुण एष प्रकाशः पूर्वस्यां भगवतो मारीचमालिनः। एषः भगवान् मरीराकाशमण्डलश्चक्रवर्ती खेचर चक्रस कुण्डलमाखण्डल दिशः दीपको ब्रह्माण्डभाण्डस्य प्रेयान् पुण्डरीकपटलस्य शोकविमुखा कोकलोकस्य अवलम्बो रोलम्बकदम्बस्य सूत्रधारा सर्वव्यवहारस्य इनश्च दिनश्च अयमेव अहोरात्रं जनयति अयमेव वत्सरं दादृशो भागेषु विभनक्ति अयमेव कारणं खरामृतूनाम् एष एवाङ्गीकरोति उत्तरं दक्षिणं चायनम् अनेनैव सम्पादिता युगभेदा अनेनैव कृतः कल्पभेदा अनेनैवा आश्रित्य भवति परमेष्ठिना परार्धसंख्या आसाव्यो चरकति बर्भति जर्हति च जगत् वेदा एतस्यैव वन्दिनः गायत्री अमुमेव गायति ब्राह्मणाः अमुमेवाहर रूपतिष्ठन्ते। धन्य एष कुलमूलं श्रीरामचन्द्रस्य प्रणम्य एष विशेषामि ते उद्देश्यन्तं भास्वन्तं प्रणमन् निजपर्णकुटीरात् निष्काम काश्चित् गुरुसेवनपटु विप्रवटु अहो चिररात्राय सुप्तोऽहं स्वप्नजाल परतन्त्रयो महान् पुण्यमयः समयो अतिवाहिता सन्ध्योपासन समयो अयम् अस्मद् गुरुचरणानां तत्सपदि अवचिनोमि कुसुमानि इति चिन्तयन् कदलीदलमेकमाकुञ्ज तृणशकलैः सन्धाय पुटकं विधाय पुष्पवचयं कर्तुमारेभे। बटुरसौ आकृत्या सुन्दरः वर्णेन गौरः जटाभिब्रह्मचारी वैशाः षोडशवर्षदेशीय कम्बुकाण्ठः आयात ललाटः सुबाहु विशाललोचन आश्वासीत् कदलीदलकुञ्जयुतस्य एतत्कुटीरस्य समतान्त पुष्पवाटिका पूर्वत् परं पवित्रपानीयं परशसहस्रं पुण्डरीकपटल परिलसितम् पत्तत्रिकुलकूजितं पूजितं पयः पूजितं सर आसीत् दक्षिणतश्चैको निर्झर झरझर ध्वनित दिगन्तरः फलपटला आस्वाद चपलित चचु पतंगकुला आक्रमणधिक विनत शाखी समूह व्याप्त सुंदर कंदरः पर्वतखंड आसीत् यावदेश ब्रह्मचारी बटुर लिपुंज मुदय कुसुम कोर कानौ चिनोति तावद् तस्यैव सतीर्थो अपरस्तत् समान्वयः कस्तूरिकारेरुषित इव श्यामः चन्दनचर्चितभालः कर्पूरगुरुछोदच्छ्रितः वक्षो बाहुदण्ड सुगन्ध पटलय रुद्रत्रिनिद्रः मन्थराणि कोरकनि कुरम्ब कान्तराल सुप्तानि मिलिन्द वृन्दानि झटित समुपसृत निवारयन् गौरवटु
मेवं वादीत। अलम्भो अलम मयैव पूर्वं वचितानि कुसुमानि त्वं तु चिरं रात्रावजागिरिति क्षिप्रं नोत्थापिता गुरुचरणा अत्र तडाग तटे सन्ध्यामुपासते सन्ध्यापिता माया निखिलाः सामग्री तेषां समीपे यां च सप्तवर्षकल्पां यामन्त्रासे निःशब्दं रुदितीं परं सुन्दरीं कलितमानव देहाम्यु सरस्वती सात्वयनं मरन्दमधुराः अपः पायन् कन्दखण्डानि भोजयन् त्वं त्रियामायाः यामत्रे मनसि से मधुना स्वापित उद्बुद्ध च पुनस्तथैव रोदिष्यति तत् परिमार्गरीयान्तेस्याः पितरौ गृहं च इति संश्रुत उषं निश्चस्य यावत् सोऽपि किञ्चित् वक्तुमीयेस्तावद् कस्मात् पर्वतशिखरे निपपातः उभयोः दृष्टिः। तस्मिन् पर्वते आसीदेको महान् कन्दरः तस्मिन्नेव महामुद्रेका समाधौ तिष्ठत् स्म कदा सा समाधिम् अङ्गीकृतवानिति कोऽपि न वेद। ग्रामीणग्रामाः समागत्य मध्ये मध्ये तं पूजयन्ति प्रणमन्त स्तुवन्ति च तं केचित् कपिल इति अपरे लोमस इति इतरे जैगीषव्य इति अन्ये च मार्कण्डेय इति विश्वसन्ति स्म सः एवाय मधुना शिखरादवतरन् ब्रह्मचारी बटुभ्याम् आदर्शि। अहो प्रबुद्धो मुनि इत्येवागच्छति इत्येवागच्छत् सत्कार्योऽयम् इति तव सम्भ्रातौ बभूवतु। अथ समापि सन्ध्यावन्दनादिक्रिये समायाते गुरु तदाज्ञा नित्यनियम सम्पादनाय प्रयाते गौरभटो छात्रगण सहकारेण प्रस्तुतासु च स्वागत सामग्रीषु इति आगम्यतां सनाथितामेष आश्रमः इति सप्ररामभिगम्य वदस्सु निखिलेषु योगीराज आगत्य तन्निर्दिष्टकाष्ठपीष्ठं भास्वा नियोद्य गिरिमारुरोह उपविशच्च तस्मिन् पूज्यमाने योगिराडुत्थतः इति आयति इति च कर्णपरम्परया बहवो जना पारिताः स्थिताः सुगठितं शरीरं सान्द्रां जटां विशालान्याङ्गानि अङ्गारप्रतिमे नयने मधुरां गम्भीरां च वाचं वर्णयन्त चकिता इव सञ्जाताः। अथ योगीराजं सपूज्य यावद्विहितं किमपि आल्पितुं तावद् कुटीराद् आश्रयत् तस्याः एव बालिकायाः सकरुरोदनं ततः किमति कुत इति किमिति कथमिति पृच्छापर्वशे योगीराजे ब्रह्मचारी गुरुना बालिकां सातितुं श्यामबटुमादिश्य कथितम्। भगवन् श्रूयतां यदि कुतूहलं ह्रः सम्पादि सायन्तं कृत्ये अत्रैव कुशा अस्तरमधिष्ठते मयि परितः समासीनेषु छात्रवर्गेषु धीर समीर स्पर्शेन मन्दमन्दमान्दोल्यमानसु व्रततिषु समुदिते यामिनी कामिनी चन्दनबिन्दौ इव इन्दौ कौमुदी कपटेन सुधा धाराम्यो वर्षति गगने अस्मात्त्रिवित्वार्ता शुश्रूषु मौनमाकलयस्सु पतङ्गकुलेषु कैरव विकास हर्ष प्रकाश मुखरेषु चञ्चुरिकेषु अस्पष्टक्षरं कम्पमान निःश्वासं स्थलथकण्ठं घर्घरितस्वनं चित्कारमात्रं दीनतामयम्
अत्यवधान श्रव्यत्वादनुमितदभिष्ठं क्रन्दनं शोषम् तत्तच्छ्रमेव चाकुत इदं किमिदमिदृश्यतां ज्ञायताम् इत्यादिच्छात्रेषु वृष्टेषु क्षणानन्तरं छात्रेणैकेन भयभीता सवेगं दीर्घनिश्वसति मृग्युव्याघ्राः अघाघ्राता अश्रुप्रवाहे स्नाता सवेपथु कन्यकैकः अङ्के निधाय समानीता चिरान्वेषणेनापि च तस्याः सहचरो वा न प्राप्ता तां च चन्द्रकलयो निर्मितां नवनीतेनैव रचितां मृणाल गौरीं कुन्दकोरकाग्रतीं सशोभं रुदतीमवलोक्य अस्माभिरपि न पारितं निरेधु नयनवाष्पाणि अथ कन्यके मा भयसि पुत्र त्वां मातुसमीपे प्रापिष्यामा दुहिता खेदं मा वह भगवती भुवंस्व किंचित पिब पय इत्येतौ भ्रात्रा यद् कथिष्यसि तदेव करिष्यामः मा स्मा रोदनय प्राणान् संशये पदवीमरोपः मा स्मा कोमलमिदं शरीरं शोकज्वाला वलीढं कार्षि इति सहब्धा बोधनेन कथमपि सबुद्धा किंचित् दुग्धं पीतवती ततश्च मया क्रोडे उपवेश्य बालिके कथय क्वा ते पितरो कथमेत स्नानसम्प्रान्ते समायाता किं ते कष्टं कथं रोदि किं वचंसि किं कुर्मः इति पृष्टा मुग्धतया अपरिकलित वाक्पाटवा भयेन विशिथिल वचन विन्यासा लज्जया अतिमन्दस्वरा शोकेन रुद्धकण्ठा चकितैव कथमपि अबोध यदस्मान् यद् एषः अस्मिन्नेदस्मिन् ग्रामे वसतः कस्यापि ब्राह्मणस्य तनयः अस्ति। एना च सुन्दरी माकलव्य कोऽपि यवन्तयो नदीतटान्मात्रदृहस्था यावच्छिन्न क्रदन्ते नीत्वा अपससार ततः कज्जुदध्वानमत्क्रियं यावद् सिधेनुकां सदृश बिभीषकस्यां क्रन्दन् कोलाहलं समयुतमीये तावत् कस्मात् कोऽपि कालः कम्बल इव भल्लूको वनान्तदुपाजगां दृष्ट्वा यवनतनयोऽसौ तत्रैव व्यक्ताः कन्यकामिमां साल्मलितरुमेकमारुरोह विप्रतनया चेयं पलाशश्रेयां प्रविश्य घोराच्छलन्यायेन इत्येव समायाताः यावद्भवेन पुनः रोदितुमारब्धवती तावदस्मच्छात्रेणैवानीतेति तदा कर्णिकोपज्वालाज्वलित इव योगी प्रवाच विक्रमराज्ये अब कथमेष पातकमयो दुराचारामुपद्रयः तत्ता सा उवाच महात्मना क्वाधिना विक्रमराजं वीरविक्रमस्य तु भारतभुवं विरहगतस्य वर्षाणां 17 व्यतीतानि क्वाधिना मन्दिरे मन्दिरे जयध्वनि क्व सम्प्रति तीर्थे तीर्थे घण्टानादा क्वाध्यप मठे मठे वेदघोषा अद्य हि वेदा विच्छिद्यवीथिष विक्षिप्यन्ते धर्मशास्त्रयुद्ध धूमध्वजेषु ध्मायन्ते पुराणानि पृष्ट्वा पानीयेषु पातयन्ते भाष्याणि भ्रसयित्वा भ्राष्ट्रेषु व्रजन्ते क्वाचिद् मन्दिराणि भिद्यन्ते क्वाचिद् तुलसीवनानि छिद्यन्ते क्वाचिद् द्वारा अपृहन्ते क्वाचिद्धनान् लुठ्यन्ते क्वाचित्तार्तनार्दा क्वाचिद् रुधिरधारा क्वाचिदग्निदाह क्वाचिद् ग्रहनिपात इत्येव श्रूयते अवलोक्यते च पारितः तदा
तदा कर्णे दुःखी चकितस्य योगीराड उवाच कथमेतत् ह्रा एव पार्वतीयाचकान् विनिर्जित्य महता जयघोषेण स्वराजधानी मायातः सीमानादित्य पदलक्षणो वीरविक्रमः यद्यपि तत्जय पताकाः महाचक्षुछोरग्रत इव समुदीयन्ते अधुनापि तेषां पटः गोमुखादीनां निनादः कर्णसंस्कुली पूरयतीव तत् कथमध्यवर्षाणां 17 शतकानि व्यतीतानि इति। ततः सर्वेषु स्तब्धेषु चकितेषु च ब्रह्मचारी गुरुणः प्रणम्य कथितं भगवन् बद्धा सिद्धासने निरुद्धं निःश्वासः प्रबोधित कुण्डलिनीकः विरजित दशेन्द्रियैरनाहत नाद तन्तुं वलाम्ब्य अज्ञाचक्रं संस्पृश्य चन्द्रमण्डलं भित्त्वा तेजा पुञ्जं विगण्य सहस्रदलकमल शान्त प्रविश्य परमात्मनं साक्षात्कृत तत्र रममाणै मृत्युञ्जयानन्दमात्र स्वरूपै धारणा वस्थितै भ्रवादर्शनै ज्ञायते कालवेगात् तस्मिन् समये भवता ते पुरुषाः अवलोकिताः तेषां पञ्चविंशतितमोऽपि पुरुषो नावलोक्यते अद्य न तानि स्रोतांसि नदीनां न सा संस्था नगराणां न सा आकृतिर्गिरीणां न सा आकृतिः विपिनानां किमधिकं कथयामो भारतवर्षमधुना अन्यादृशमेव सम्पन्नमस्ति। इदमाकर्ण्य किञ्चित् स्मृत्यो परितो अवलोक्य च योगी जगात् सत्यं न लक्षितो मया समयोगा युधिष्ठिरे समये कलिसमाधिरहं वैक्रमसमये उदयस्थानं पुनश्च वैक्रमसमये समाधिमाकलये अस्मिन् दुराचारमये समये अहमुत्थितो अस्मि। अहं पुनर्गत्वा समाधिमेव कलिष्यामि किन्तु तावत् संक्षिप्य कथ्यतां का दशा भारतवर्षस्येति। तथा संश्रुत्य भारतवर्षी दशा संस्मरण संजात शोको हृदयश्च प्रसादसंभारोदगिरिन् श्रमेणे वातिमन्त्रेण स्वरेण महस्मा धर्मध्वजन् घोषणेन योगिराजस्य धैर्यमवधीर्य इति कण्ठं रुद्धन्ते वाष्पान् निगृह्य नेत्रे प्रमज्य ऊष्रं निःश्वस्य कातराभ्यामिव नयनाभ्यां परितो अवलोक्य ब्रह्मचारी गुरुः प्रवक्तुमारभत भगवन् दम्भोलिघटितेयं रसनः यदारुर्दानवोदन्तो दीर्यते लोहसारमयं हृदयं यत् संस्मृत्य यावनाय परसहस्रान् दुराचारान् शतधा न विद्यते भस्मसाच्च न भवत् दीर्घेस्मान् ये अध्यापजीवास्मा श्वासिमा विश्रामा आत्मन् आदिवंशा अभिमन्यामहे। उपक्रममुमाकर्ण्य अवलोक्य च मुने वृणायमानं हरिदाद्रवच्छालितमिवन्दनं निपतद्वारबिन्दूनि नयने अचिन्तरोमकञ्चुकं शरीरं कम्पमानं धरं भाज्यमानं च स्वरम् अवागच्छत् सकलान् अर्थमयः सकलवञ्चनामयः सकलपापमयः सकलोपद्रवमयच्छायं वृत्तान्त अतएव तत्स्मरणमात्रे रामि खिद्यत एष हृदये तत्राहमेनं निरर्थं जिघलिष्यामि न वा चिखेदयिष्यामि इति च विचिन्त्य मुने विलक्षणोऽयं भगवान् सकलकलाकलापः कलनः सकलकालनः करालः कालः स एव कदाचित् पयः पूरिताम्य कूपारतलानि मरुकरोत् सिंहः व्याघ्रः भल्लूक गण्डक फेरु शश सहस्र
व्याप्तान्यरण्यानि जनपदी करोति मंदिर प्रसाद हम्र श्रृंगाटक चतुरोद्यान तराग गोष्ठमयानि नगराणि च काननी करोति निरीक्ष्यतां कदाचिदस्मिन्नेव भारतवर्षे याजुके राजसूयादियज्ञा व्ययाजिषत् कदाचिह् वर्षवाता अतपो हिमसहानि तापंसि अतापिशत् सम्प्रति तु म्लेच्छः गार्वो ह्यन्ते वेदा विदीर्यन्ते स्मृत्या समृद्धन्ते मन्दिराणि मन्दुरीक्रियते सत्याः पास्यन्ते शतश्च सत्ताप्यन्ते सर्वमेतन्माहात्म्यं तस्यैव महाकालस्येति कथं धीरधौर्यो अपि धैर्यविधुर्यसि शान्तिमाकल्य तिसङ्गक्षेपणे कथय यवनराजवृत्तान्तं न जाने किमित्यनावश्यकमपि श्रूयते मे हृदयम् इति कथयित्वा तुलसीमवतस्तेः। अथ सः मुनि भगवन् धैर्येण प्रसादेन प्रतापेन तेजसा वीर्येण विक्रमेण शान्त्या श्रिया सौख्येन धर्मेण विद्या च सममेव परलोकं सनाथितवती तत्र भवत् वीरविक्रमादित्ये शनैः शनैः पारस्परिक विरोध विशिथिलीकृत स्नेहबन्धेषु राजसु भाम्नि भूभृङ्ग भूरिभाव प्रभाव पराभूता वैभवेषु भटेषु स्वार्थ चिंता संतान वितानय कतानेष्वमात्यवर्गेषु प्रशंसा मात्र प्रियोषु प्रभुषु इंद्रसत्तम वरुणोत्तम कुबेरोत्तम इति वर्णनमात्र शक्तेषु बुद्धिजननेषु कश्चन गजनी स्थान निवासी महामदो यवनः शशेन प्राविशत् भारतवर्षे सा च प्रज्ञा विलुठ्य मन्दिरान् निपात्य प्रतिमा विभिद्य परस्तान् जनांश दासीकृत्य शतस्य ऊर्ध्वेषु रत्नान्यारोप्य स्वदेशं नैसीत् एवं सा ज्ञातास्वाद पौनः पुण्येन 12 वारमागत्य भारतं लुलुण्ठत् तस्मिन्नेव च स्वसंरम्भे एकदा गुर्जरदेशे चूडायितं सोमनाथतीर्थमपि धूलीचकार। अद्य तु तत्तीर्थस्य नामापि केनापि न स्मर्यते परं तत्समये तु लोकोत्तरं तस्य वैभवम् आसीत्। तत्हि महार्घ वैडूर्य पद्मराग माणिक्य मुक्ताफलादि जटितानि कपाटानि स्तम्भानि ग्रहाग्रहरी भित्तिवल्भी विकिटानि च निमर्थ रत्ननिचयमादाय शतद्रयं मरसुवर्ण सशृङ्खलावलम्बिनी चञ्चुजा कवच चकितीकृतावलोकचकलोचनं निश्चयां महाघण्टं प्रहाय संग्रहा महादेव मूर्तावपि गदामुदुतुलत्। अथ वीरगृहीतमखिलं वित्तं पराजिता आर्यसेना वन्दीकृता वयं सञ्चितं मलं यशा इतोऽपि न सम्यत् ते क्रोधिश्चेद् स्मताडय मारय छिन्नी भिन्नी पातय मंजय खण्डय कर्तय ज्वलय किन्तु तजेमां किञ्चित्करी जडां महादेव प्रतिमां याद्यौ च स्वीकरोषि तद् गृहाणां स्मनोदन्यदपि सुवर्णकोटिद्वयं त्रयस्वमयना भगवन्मूर्ति स्प्राक्षी साम्राड्यं कथयत्सु रुदत्सु पतत्सु विलुण्ठत्सु प्ररमत्सु च पूजकवर्गेषु नाह मूर्ति विक्राम किन्तु भिन्नद इति संगर्ज जनताया हाहाकार कल माकर्यन् घोरगदया मूर्तिं त्रुटत् गदापात समकालमेव चानेकारबुध पदमुद्रा मूल्यानि रत्नानि
मूर्तिमध्यादुच्छालितानि परितो अवाकीर्तयन्त सा च दग्धमुखा तानि रत्नानि मूर्तिखण्डानि च क्रमेलकपृष्ठेष्वारोप्य सिन्धुनदमूर्तिं स्वकीयं विजयध्वजिनी गजनीं नाम राजधानी प्रविशत। अथ कालक्रमेण सप्ताशीत्युत्तरसहस्रतमे दशशतासि वैक्रमशब्दे सशोकं संकष्टं च प्रारास्तवती महामदे गौरदेशवासी काशिद शहाबुद्दीन नामा प्रथमं गजनीदेशमाक्रम्य महामदकुलं धर्मराजलोकाध्वनीनं विधाय सर्वाः प्रजाश्च पशुमारं मारयित्वा तद्रुधिरार्धमृदा गौरदेशे बहून् गृहान् निर्माय चतुर्लिङ्ग्या अनेकिन्या भारतवर्षे प्रविश्य शीतलशोणितानप्यशयन् पञ्चाशदुत्तरद्वादशशतमिते अब्दे 1250 दिल्लीमश्रयाम्बभूव। ततो दिल्लीश्वरं पृथ्वीराजं कान्यकुब्जेश्वरं जयचन्द्रः च पारस्परिकविरोधज्वरग्रस्तं विस्मृत राजनीतिं भारतवर्ष दुर्भाग्यमाणमाकलय्या न्यासेनोभावपि विशस्य वाराणसीपर्यन्तं खण्डलमङ्कटकं कीटं महारत्नमिव महाराज्यम् अङ्गीचकार। तेन वाराणस्यामपि बहवो अस्तिगिरया प्रचिताः। रिक्तरङ्गभङ्गा गङ्गा अपि सोढीकृता परसहस्राणि च देवमन्दिराणि भूमिसाकृत्यातानि स एव प्रधानेन भारते यावन्राज्यकुरा आरोपको अभूत् तस्यैव च कश्चित् कीर्तिदास कुतुबुद्दीननामः प्रथम भारतसम्राट्ः सञ्जातः। तमारभ्याद्यावधि राक्षसा एव राज्यमकार्षु दानवा एव च दीनानदीदलन् अभूत्। केवलम् अकबरशाह नामा यद्यपि घोरशत्रु भारतवर्षस्य तथापि शान्तिप्रियो विद्वत्प्रियश्च अस्यैव प्रपौत्रो मूर्तिं कलियुगं गृहीतविग्रह इव च धर्म आलमगीरोपाधिधारी औरङ्गजेबः सम्प्रति दिल्लीवल्लभतां कलङ्कितम् अस्यैव पताकः केकयेषु मत्स्येषु मगधेषु अंगेषु वाङ्गेषु कलिङ्गेषु च दोधीयन्ते। केवलं दक्षिणदेशे अधुना अपश्य परिपूरो नाधिकारः संवृत्तः। दक्षिणदेशो हि पर्वतबहुलो अस्ति। अरण्यानि सङ्कुलश्चास्तीत् चिरोद्योगेनापि नायमस्कन्म महाराष्ट्रकेसरिणो हस्तितं सम्प्राप्त मत्स्यैवात्मीयोः दक्षिणदेशशासकत्वेन शास्तिखानं नामा प्रेष्यत इति श्रूयते। महाराष्ट्रदेशरत्नं यवनशोणित पिपासा आकुलकृपाणः वीरता सीमान्तनी सीमन सुंदर शांत सिंदूर दान दिव्य मानदोदर्द मुकुट मणिं राष्ट्राणां भूषणं भटानां निर्धनीतिं कुलभवनं कौशलानां पारावारा परमोत्साहानां कश्चन प्रातः स्मरणी स्वधर्मः अग्रह ग्रहिल शिव इव धृतावतार शिववीरस्मिन् पुण्यनगर आत्रदी सेव सिंहदुर्गे शशेनो निवसति
विजयपुराधीशसेन सम्प्राप्तमस्य प्रबद्धं वैरं कार्यं व साधेयं देहं व पातेयम् इत्यस्यार्गर्भा महती प्रतिज्ञा सतीनां सतां त्रैवर्णिकस्य आर्यकुलस्य धर्मस्य भारतवर्षस्य च आशासन्तानं वितान् अस्यामेव आश्रयमेव वर्तमानः दशा भारतवर्षस्य किमधिकं विनिवेदयामो योगबलावगता सकलगोप्यत्वं वृत्तान्तेषु योगिराजेषु इति कथयित्वा वीररामः तदा कर्णे विविधभावभङ्गभासुरवदनो योगिराजो मुनिराजं तस्थसहराश्च निपुणं निरीक्ष्य तेषामपि वीरान्तरङ्गात् तम् अङ्गीकृत्य मुनिवेशव्याजेन स्वधर्म रक्षाव्रतीन् चौरीकृत्य विजयतां शिववीरा सिद्ध्यन्तु भवतां मनोरथा इति मन्दं व्यवहारसीत्। अथ किमपि पिपृच्छामीति शनैर्विधाय वृद्धकरसम्पुटेः सोत्कण्ठे जटिलमुनो अवगतं यवनयुद्धे विजय एव दैवादापदग्रस्तोऽपि च सखीसाहाय्येन आत्मानमुद्धरयिष्यति इति समभारयित मुनिश्च गृहीतमित्युदीर्य पुनः किञ्चित् विचारेण स्मृत्वेन च दीर्घमुष्रं निश्चयश्च रोध्यमानैरपि किञ्चिद् गतै बाष्पबिन्दुभिराकुलनयनो भगवन् प्रायो दुर्लभो युष्माद्रक्षाणां साक्षात्कार इत्यपरा अपि आच्छादयति माम् इति निवेद्य सा च आम् उरीकृतं जीवति सः सुखनः आवास्ते इत्युदीरितम् अथ तां कदा द्रक्ष्यामि इति पुनः पृष्टवती तद्धिर्वाह समये द्रक्ष्यसि इत्यभिधाय बहून् सत्तावनां वचनानि च गम्भीरस्वरेण रोकयित्वा सपदि उपत्यकां गण्डशैलान् अधित्यतां च आरुरोह पुनस्तस्मिन्नेव पर्वतकन्दरे तपस्तुं जगाम। ततः शनैः शनैः निर्यातेषु परिचितजनेषु संवृत्त च निर्मक्षिकैः मुनिगौरभटमुहुर्विजयपुराधीशः आज्ञया शिववीरेण सह योद्धुं रसेनं स्थितस्य अफजलखानस्य विषये यावद् किमपि पृष्टुमियेष तावद् पादचारध्वनिभिः कस्यापि श्रोषीति तमवार्तायाः अन्यमनस्के इव मुनौ गौरभटुरपि तेनैव ध्वनिनः कर्णयोराकृष्ट इव समुत्थाय निपुणं परितोः निरीक्ष्य पर्यट्य कोऽयम् इति च सम्प्रेड्य बृहत्तं कम्पनम् अवलोक्य पुनर्निवर्तं मन्ये मर्जाल कोऽपि इति मन्दं मन्दं गुरवे निवेद्य पुनस्तः वोपो विवेश मुनिश्च मा स्म काश्चिदरः श्रोषीत शशाङ्क क्षणं विरम्य पुनरुपन्यस्तु मारेभे। वस्त गौरसिंह अहमत्यं तुष्यामि त्वयि यत् त्वमेकाकी अफजलखानः तत्रेण स्वान् तेन दासीकृतान् पञ्चब्राह्मणतनयाश्च मोचयित्वा आनीतवानसीत् कथं न भवेरीदृशः कुलमेवेदृशं राजपूतदेशीयक्षत्रियाणां तावद् पुनर्श्रूयत मर्मरः पादक्षेपश्च ततः विरम्य मुनिः स्वयमुत्थाय प्रोच्च शिलापीठमेकमारुह्य निपुणतया पारितः पश्चात्रापि कारणं किमपि नोलोकयामास चरणाक्षेपशब्दस्य अतः पुनरेकतानेन निपुणं निरीक्षमाणेन गौरसिंहेन दृष्टं यत् कुटीरं निकृष्टनिष्कुष्टः कदलीकुटे धृतराष्ट्रवो अतितरां
कम्यन्ते इति। वस्तु गौरसिंह, अहम् अत्यन्तं तुष्यामि त्वयि यत् त्वमेकाकी अफजलखानः स्त्रीन् स्वान् तेन दासीकृतान् पञ्च ब्राह्मणतनयास्तमोचयित्वा आनीतवानसीत्। कथं न भवेरीदृशः कुलमेवेदृशं राजपूतदेशीयक्षत्रियाणां तावद् पुनर्श्रुतमर्मराः पादक्षेपश्च। ततो विरम्य मुनिः स्वयमुत्थाय प्रोच्च शिलापीठमेकमारुह्य निपुणतया पारितः। पश्चात्रापि कारणं किमपि नवलोकयामास चराक्षेपशब्दस्य। अतः पुनरेकतानेन निपुणं निरीक्षणमात्रेण गौरसिंहेन दृष्टं यत् कुटीरनिकटनिष्कुष्टः कदलीकूटे धृतराष्ट्रवो अतितरां कम्पन्ते इति। तदेव संशयस्थानमित्यङ्गुल्या निदर्श्य कुटीरवल्लीके गोपयित्वा स्थापितानामसीनामेकमाक्रस्य रिक्तहस्तेनैव मुनिनः पृष्ठतोऽनुगम्यमानः कपोलतलविलम्बमानान् त्रस्वशुम्भिनः कुटिलकचान् वामकराङ्गुलिभिरपसारयन् मुनिवेशोऽपि किञ्चित् कोपाकषायितनयनः करकम्पितकृपाणो महादेव मारीराध युषितपशुवेशो अर्जुन इव शान्तवीररसद्रयस्नाता सपदि समागतवान्। तत्रिकटे अपश्च लताप्रतान् वितान् वेष्टिस्तम्भा स्तम्भ तृतीयस्त मध्ये नीलवस्त्रखण्डवेष्टिस्तमूर्धान् हरितकञ्चुकं श्यामवसनानर्द्र कटितटकर्बुराधोवसनं काकासने नोपविष्टं रम्भालवालं लग्नाधोमुखं खड्गस्सरोन्नतस्य विप्रस्तहस्तयुगलं लसुनगन्धभिर्निरासौ कदलीकिसलयानि मलयन्तं नवाङ्कुरिते श्मश्रुश्रेणी उच्छलेन कलङ्कलितानं विशन्ति वर्षकल्पयवनयुगं। ततः परस्परं चक्षुषे सम्पन्ने दृष्टौ आहितनिश्चित्य उत्प्लुत्य कृपाणमाक्रस्य युयुष सोऽपि सम्मुखमवतस्ते। ततस्तयोरेवं सञ्जातः परस्परमालापः। गौरसिंहः क्रतोरे यवनकुलकलङ्काः यवनयुवकाः आह वयमपि कुत इति पृष्टव्या भारती कन्दरेष्वापि वयं विश्रामः शृङ्गाः लाङ्गूलविहीनानां हिन्दपदव्यवहाराणां च युष्मावृक्षाणां पशूनां खेटक्रीडाः रमामहे। गौरसिंहः सक्रोधं विहाय वयमपि तु स्वाङ्गागसंवृत्या शिवस्य गृहे अत्रैव निवसामः। तत् सुप्रभातमाद्य स्वामिनो त्वं दीर्घं दावदहने पतङ्गयुतोऽसि। यवनयुवक अरे रे वाचाल ह्यः रात्रौ युष्मकुटीरे रुदितीं समायातां ब्राह्मणतनया सपदि प्रयच्छत्। तत् कदाचिद्देयः जीवितोऽपि त्यजेयम् अन्यथा मदसिभुजङ्गिन्यां दृष्टां क्षणात् कथावशेषः संवर्थः। कलकलमेतमाकर्ण्य श्यामवटुरपि कन्यासमीपदुत्थाय पृष्ट्वा च हन्तुमेतं
वराकं पर्याप्तो अयं गौरसिंह इतिमा स्मः गमदन्यो अपि काश्चित् कन्यकामुपजिहीर्षुरिति वल्लिकादेयं विकटखड्गामकृत्य सरोः गृहीत्वा कन्यकः रक्षान् तदुचितकुटीरनिकट एव तस्थौ गौरसिंहस्तु कुटीरान्तः कन्यका अस्ति सा च यवनवद् व्यसनिभिः मयि जीवति न शक्या द्रष्टुमपि किं नाम पृष्ठं तद् तावद् तव कावोष शोणित त्रसित एव चन्द्रहासो नः चलति तावत् कूर्च्छन् वः उत्फालं वः यच्चिकीर्षसि तद्विदेह इत्युक्ता व्यालीढमर्यादया सज्जः समतिष्ठत्। ततो गौरसिंहः दक्षिणान् वामांश्च परश्चातान् कृपाणमार्गान् अङ्गीकृतवतः दिनकरकरस्पर्श चतुर्गुणीकृति चाकचक्यः चन्द्रहास चमत्कारश्च सूस्य मुष्यत यवनयुवक हतकस्य केनाप्युपलक्षितोद्योगाः आकस्मादेव श्वासिनः कलितक्लेद संजात स्वेदजलजालं विशिथिलकचकुलमालं भग्नभ्रूभयानकभालं शिरश्छेद अथ मुनिरपदारिं कुसुमास्तराच्छत्रायमिव गाढरुधिरदिग्ध्यानां ज्वलदाङ्गारचितायामिव वसुधायां शयानं वियुज्यमानं भारतभूमालिङ्गन्तमिव निर्जीवी भवदङ्गबन्ध चालनपरं शोणित संघात व्याजेनातः स्थितरजोरशिबिवोद्गिरिन्तः कलितसायन्त घना अडम्बर बिभ्रम सतत ताम्रचूर्ण भक्षणपातकेनैव ताम्रीकृतं छिन्नकन्धरं यवनहतकमलोक्य सहर्ष ससाधुवादं सरोमो दुग्धं च गौरसिंहमाश्लिष्य भूभृङ्गे मात्रा अज्ञाप्तेन भृत्येन मृतककञ्चिकटिबन्धोऽशिशादिकं मन्विष्यानीतं पत्रमेकमादाय सगृहं स्वकुटीरं प्राविवेश। यह था शिवराज विजय का प्रथम विराम, जो कि अंबिकादत्त व्यास द्वारा रचा गया है। इत अंबिकादत्त व्यास विरचित शिवराज विजय संपूर्ण। नमः संस्कृताय मित्रों, ये शिवराज विजय का मूल वाचन था। नमः संस्कृताय।